गुरुकुली में अभी भवन पुरुष होता रहा, परंतु पिपासग्रस्ताः वक्तारो भगवत सन्ति। अतएव मासिक वाक्यार्थ सभा न्याय व्याकरण वेदांत संस्कृत साहित्य योग आयुर्वेद ज्योतिषादि विषयेषु आयोजनीया इति मया प्रार्थिताः वरगेडी महाभागाः। तेनैव कारणेन मतत्रय मीमांसा इत्यनेन विचारेण प्रारब्ध विद्वज्जनं मंडिता शोभमाना इयं वाक्यार्थसभा। तत्र आधुनिके संगणके युगे क्लिष्टानां वेदांत विचाराणां एवं तत्वार्थवाद विवाद चर्चादीनां पठनेन अध्ययनेन अध्यापनेन अनुष्ठानेन किं प्राप्तुं शक्यते, किं प्राप्तव्यम् अस्ति इति सर्वेभ्यो तत्र एवं शंका भाति एव, भक्तॄणां हृदि अपि सूक्ष्मतया भाति एव सा शंका। परन्तु सर्वेषां प्रोत्साहनाय, सर्वेषां बोधनाय, नो चेत् तेषां कार्यालय बद्धत्वात् बहवः तत्र वदन्तः सन्ति, श्रोतारः पठितारः प्रवेग विवेक चूडामणयः मानवकाः अपि पठन्तः सन्ति, परन्तु तेषां हृदि यदि पुस्तकानां लेखनं वा सभासु गौरवं वा एवं शास्त्राणां पोषणं वा इत्यादिकं सामान्यदृष्ट्या हृदि मत्वा बहवः प्रयतमानाः प्रवृत्तमानाः स्युः, परन्तु वास्तविकबुद्ध्या अनेन ज्ञानेन किं प्राप्नुमः, प्रत्यक्षं किं प्राप्नुमः, झटिति किं प्राप्नुमः, एवं बहुलाभकरं किमपि प्राप्नुमो वा न वा इत्यादिकं तत्र विचिन्त्यमाना एव सन्ति सर्वे जनाः। यथा अस्माकं लौकिकानां कार्याणां सिद्धये किं करणीयं, कथं करणीयम्, अस्माकम् अभीष्टसिद्ध्यर्थं क्रियमाणं कार्यं कथं तत् हस्तगतं भवेत्, तस्मिन् विषये अनेकाः अपायाः एवम् अपायानां कण्ठन उपायाः इति बहवः विद्यन्ते। सामान्यविषये अपि गृहनिर्माणविषये वा पाकशास्त्रविषये वा यत्किमपि तद्भवेत्, परन्तु सर्वत्र साधन उपाय अपायवारण कार्यसिद्धि ग्रहण धरण योग्यतास्थापनादयः अङ्गीक्रियन्ते सर्वत्र सर्वैः। एवं सामान्यप्रत्यक्षास्पदानां विषयाणां शरीरे यः कोऽपि आमयो भवति चेत् शरीरस्य धरणम् अस्माभिः क्रियते, अस्माकं शरीरे एव, परन्तु कञ्चन वैद्यम् अगतङ्कारं दृष्ट्वा किम् अभवत्, मयि किमर्थम् एवं प्रवहति प्रभवति इत्यादिकम् आपृच्य तेषाम् आज्ञापालनमेव अस्माभिः क्रियते। शरीरस्य अनुभूतिः पीडा वा औषधद्वारा प्राप्त रोगविमुक्तिर्वा अस्माभिः अनुभूयते, यद्यपि तस्य विषये मार्गदर्शनं उपायप्रदर्शनं क्षेमकरणञ्च अन्येन कश्चन तत्त्वज्ञेन क्रियते इति अस्माभिः अनुभूयते अयं विषयः। सामान्ये प्रत्यक्षास्पदे लौकिके विषये अन्येषां ज्ञानसम्पन्नानां तत्विषये कुशलानां तत्पराणां दीक्षितानां सन्नद्धानाम् अर्हता परिपूरितानां सहाय अस्माभिः अपेक्षते चेत् अद्रेश्य अग्राह्य अगोत्रम् अचक्षुश्रोत्रम् इत्यादिकं यद् उपनिषत्सु अस्माभिः अधीतोऽयं विषयः धियः वाचः अगोचरः आत्म मोक्ष परब्रह्म इत्यादि सर्वे पदार्थाः इन्द्रिय अतीताः, तादृशानां विषयाणां परिपूर्ण अवगाहनम् अनुष्ठानं प्राप्तिः केनचन विशिष्टसाधनेनैव प्राप्तुं शक्यते इति सिद्धान्तः। अत एव मतस्य आवश्यकता, मतशब्दस्य अर्थः कः, आवश्यकता एवम् अपायाः उपायाः नो चेत् औषधादयः, मनज्ञाने मन अवबोधने इति धातु तत्र। अत एव तत्त्वहितपुरुषार्थानां ज्ञातव्यानां विषयाणां पारस्पर्यं सम्बन्धादयः एवं प्राप्ति उपायाः तत्र प्राप्तिलक्षणञ्च प्राप्यलक्षणञ्च साधनलक्षणञ्च सिद्धिलक्षणञ्च
इति सर्वं तत्र समन्वयत्वेन अस्माभिः मतशब्देन अवगम्यते अनुष्ठीयते सम्प्राप्यते च अत एव तत्त्वानि तत्र चित् अचित् ईश्वर इति अस्माकं विशिष्टाद्वैतनये श्रीरामानुजाचार्ये अभिप्रियते तत्त्वत्रयमिति एवं हितादयः प्राप्तिसाधनानि पुरुषार्थादयः सर्वे जानन्ति पुरुषार्थादयः धर्मार्थकाममोक्षः एवं मतस्य आवश्यकता अस्ति वा न वा इति काचन शङ्का अधुना जायते मतद्वारा कलहः समुत्पद्यते मतद्वारा तत्र विप्रतिपद्यन्ते जनाः विप्रतिपन्नानां जनानां मध्ये कलहः सञ्जायते एवं सङ्घः कदाचित् न जायते इति मतानां खण्डनम् एवं नूतनमतस्य उत्पादनं कैश्चित् अभिप्रियते सर्वेषां मतानां सङ्कलनं कैश्चित् अभिप्रियते सर्वेषां मतानां समग्रखण्डनं कृत्वा निर्मतस्य सामाजिकस्य परिकल्पनं तत्र केचन जनाः परिकल्पमानास्सन्ति तस्मिन् विषये मतस्य आवश्यकता का आधुनिके समाजे अस्माकं यादृशी परिस्थितिः अधुना विद्यते तत्सर्वमपि परिशील्य मतस्य आवश्यकता अस्माभिः सम्पादितव्या स्थापितव्या एवं मतं विना परब्रह्मणः ब्रह्मविदाप्नोति परम् इति श्रुतिः ऐहिकलोके विद्यमानानां धर्मार्थादिपुरुषाणां पुरुषार्थानामपि शास्त्रेषु उच्यते किल सर्वेषां पुरुषार्थानां दाता परमात्मा एव पुरुषोत्तम एव तं विना स्वबुद्ध्या परिमितबुद्ध्या नो चेत् यान्त्रिकवैज्ञानिक उपायद्वारा यत्किमपि क्रियते न तु तत्र दीर्घबलाय दीर्घफलाय च प्लवाह्येते अदृढा यज्ञरूपा इत्युक्तम् अत एव अदृढा यज्ञरूपा प्लवा एव वैज्ञानिक सामाजिक प्रभुत्वादि बहुत्र विद्यमानेषु उपायेषु ये ये विषयाः अङ्गीकार्याः अङ्गीकृताः आचरिता विद्यन्ते ते सर्वे कार्यक्रमाः अदृढा एव अत एव या ब्रह्मविद् सा एव परम् आप्नोति तद्धर्मविषये वा नो चेत् आर्थिकविषये वा सामाजिकवृद्धिविषये वा वैज्ञानिकप्रगतिविषये वा ब्रह्मज्ञानं विना सामान्यज्ञानेन यदद् अवाप्नोति तत्सत् सर्वम् उपायवेशास्पदम् अपाय एव परिपूर्णनित्यनिष्कळङ्कनिरवधिकसुखप्रदायकः ब्रह्म एव अत एव ब्रह्मज्ञानेनैव निरन्तरसौख्यं लोकस्य कल्याणाय समाजस्य प्रगतेः भवति इत्यर्थः अत एव मतज्ञानं विना किञ्चित् सा तु अंशी सर्वे इमे अंशभूताः अंशीभूतस्य पुरुषोत्तमस्य परब्रह्मणः अनवधिक अतिशय असङ्ख्येयकल्याणगुणगणौघस्य ज्ञानं विना तस्य पुरुषकार तस्य अनुग्रहलवलेशवीक्षणं विना अंशीभूतानां लवलेशमात्रस्यापि सुखस्य सौख्यस्य ग्रहणं कर्तुं न सम्भाव्यते इति विषयः ते मतज्ञानेन न केवलं सम्प्रदायस्य मतस्य समयस्य उपासनामार्गस्य प्रगतिः सामान्यजनानां नैतिकमूल्यप्रशिक्षणं प्रारभ्य सामान्यज्ञानप्राप्तिपर्यन्तं तत्पर्यवसति ऐहिके भगवद्ज्ञानप्राप्ति प्रारभ्य तस्मिन् विषये प्रारभ्य भगवत्प्राप्तिपर्यन्तं पर्यवसति आमुष्मिकविषये ऐहिकविषये वा राज्यप्राप्तिर्वा स्वर्गप्राप्तिर्वा मोक्षप्राप्तिर्वा भगवत्कैङ्कर्यविषये वा आचार्यभागवतानां पूजनकैङ्कर्यादिविषयेषु वा यः कोऽपि भवतु पुरुषार्थः परन्तु तत्र तत्र भगवन्तं विना न किमपि चलति इत्यर्थः तेव मतस्य अपायाः कीदृशाः अहङ्कारः एवं मतेषु अवान्तरभेदाः तेषु आधिक्यम् एवं केषाञ्चन जनानां तिरस्कारः केषाञ्चन जनानां पुरस्कारः अस्थाने तिरस्कारः अस्थाने पुरस्कारः इति मतान्तर अपायाः तत्र मत अनुयायिनः विद्यन्ते ये विद्यन्ते अधुना तैः परिकल्पिता सङ्कल्पिता उपायाः अपायाः विद्यन्ते एवं